श्रोतेहू नमस्कार प्रतिवर्षाप्रमाणे शारदीय नवरात्र महोत्सवानिमित्त कुलदेवते प्रीत्यर्थ कुलदेवतेच्या प्रतिकात्मक रूपाला म्हणजे जगदंबेचा एखादा छोटासा फोटो एखादी प्रतिमा एखादं यंत्र एखादा शिक्का यावर करूया विविध अर्चन आज पहिला दिवस आज करूया अक्षतार्चन नेहमीप्रमाणे पूर्वतयारी करून घेऊ ज्यामध्ये आपल्याला बसायला आसन आपल्यासमोर छोटीशी रांगोळी पळी पेला ताम्ह पाणी फुल तेला तुपाचा दिवा धूप प्रज्वलित करून घ्यायचा हळद कुंकू गुलाल अक्षता दाखवण्यासाठी नैवेद्य ओवाळण्यासाठी कापूर आणि अर्चनाचं साहित्य समोर एखाद्या छोट्या ताटलीमध्ये जगदंबेचं प्रतिकात्मक रूप नेहमीप्रमाणे पूजा चालू असताना आपल्याला थांबायचं असेल तर आपला ऑडिओ पॉज करायचा जेणेकरून आपल्याला पूजा करायला सोयीस्कर होईल तर अर्चनाला सुरुवात करूया आपल्या कपाळी हळदी कुंकू लावून घ्या स्वस्तेस्तुया विनाशाख्या पुण्यकल्याण वृद्धीरा विनायक प्रिया नित्यंतांच्या हा डोळ्याला पाणी लावा अपवित्र पवित्रो वा सर्वावस्थांगतो पिवा यस्मरेत पुंडरीकाक्षं सवाय बंधर शुचि सर्वम शुचि हि हात जोडून मनामध्ये कुलदेवतेचं गुरुंचं आईवडिलांचं स्मरण करा मनोभावे मनामध्ये त्यांना नमस्कार करा मातृदेवो भव पितृदेवो भव आचार्य देवो भव अतिथि देवो भव सर्वेभ्यो देवेभ्यो ब्राह्मणेभ्यो नमो नमः विनायकम् गुरुम् भानुम् ब्रह्मा विष्णुमहेश्वरान् सरस्वतीम् प्रणम्यादौ सर्वकार्यार्थसिद्धये आपल्या उजव्या हातामध्ये पाणी घ्या त्यामध्ये अक्षत टाका तिथि विष्णुस्तथा वारु नक्षत्रम् विष्णुरेव च योगश्च करणम् चैव सर्वविष्णोमयम् जगत् अप्ल गोत्रमः गोत्रोच्चारः अप्लना मना, मम आत्मनः श्रुतिस्मृति प्राप्तियर्थम जगदम्बा देवता कृपाशीर्वाद प्राप्त्यर्थं निमित्तेन जगदम्बा प्रतिमायाम् प्रथमदिने अक्षतार्चनम् करिष्ये समुर्ब्राह्मणामध्ये सोळुन्द्या तत्रादौ निर्विघ्नता सिद्ध्यर्थम् च करिष्येत् वक्रतुण्डमहाकाय कोटिसूर्य समप्रभ निर्विघ्नम् कुरु मे देवो सर्वकार्येषु सर्वदा नमस्कार करा दीपदेवताय नम जमिनीला नमस्कार करा भूमिदेवताय नम सूर्याला नमस्कार करा सवितृ नारायणाय नम पूजेला घेतलेल्या पाण्याला नमस्कार करा गंगादि सरस्वती देवताय नम सर्वपचारा नमस्कारांमर्पयामी पळीभर पाणी ताम्ह सोडून द्या नम प्रतिमेवर अर्चन करणार आहोत एका प्रतिमा समोर घ्यायची आहे कार्यमा समोर्या विद्युदाम समप्रभा मृगपति स्कन्धस्थिता कन्याभिकर बालखेट विलसधस्ताभिरा सेवितां हस्तैश्चक्र धरालिखेट विशिखांश्चापङ्गुणं तर्जनीं बिभ्राणां मनलात्मिकाम् शशिधरां भजे जगदम्बा माता की जय डाव्या हातामध्ये अर्चनाच साहित्य घ्यायचंय उजव्या हाताने साहित्य समर्पण करायचंय यासाठी उजव्या हाताची मधली दोन बोट आणि अंठा यामध्ये साहित्य धरून मग ते अर्पण करायचंय मी देवीचं नाव घेतलं की शक्य झालं तर माझ्या मागे ते नाव घ्यायचंय अर्चनाला सुवात् करूया महाविद्यायै नमः जगन्मात्र्यै नमः महालक्ष्म्यै नमः शिवप्रियायै नमः विष्णुमायायै नमः शुभायै नमः शान्तायै नमः सिद्ध्यायै नमः सिद्धसरस्वत्यै नमः क्षमायै नमः कान्त्यै नमः प्रभायै नमः ज्योत्स्नायै नमः पार्वत्यै नमः सर्वमङ्गलाय नमः हिङ्गुलायै नमः चण्डिकायै नमः तान्तायै नमः पद्मायै नमः लक्ष्म्यै नमः हरिप्रियायै नमः त्रिपुरानन्दिन्यै नमः नन्दायै नमः सुनन्दायै नमः सुखन्दितायै नमः यज्ञविद्यायै नमः महामायायै नमः वेदमात्रे नमः सुधायै नमः धृत्यै नमः प्रीत्यै नमः प्रियायै नमः प्रसिद्ध्यायै नमः मृडान्यै नमः विन्ध्यवासिन्यै नमः सिद्धविद्यायै नमः महाशक्त्यै नमः पृथिव्यै नमः नारदसेवितायै नमः पुरुहृतप्रियायै नमः कान्त्यै नमः कामिन्यै नमः पद्मलोचनायै नमः परुधिन्यै नमः महामात्रे नमः दुर्गायै नमः दुर्गार्तिनाशिन्यै नमः ज्वालायै नमः सुगोत्रायै नमः ज्योत्यै नमः कुमुदवासिन्यै नमः दुर्गायै नमः दुर्लभायै नमः विद्यायै नमः स्वरगत्यै नमः पुरवासिन्यै नमः अपर्णायै नमः शाम्बर्यै नमः मायायै नमः मदिरायै नमः मृदुहासिन्यै नमः नारायण्यै नमः महानिद्रायै नमः योगनिद्रायै नमः प्रभावत्यै नमः प्रज्ञायै नमः अपरिमितायै नमः प्राज्ञायै नमः तारायै नमः मधुमत्यै नमः मधवे नमः क्षीरार्णवसुतायै नमः बालायै नमः बालिकायै नमः सिंहगामिन्यै नमः ओङ्काराय नमः सुधाकारायै नमः चेतनायै नमः कोपनायै नमः क्षित्यै नमः राजनीत्यै नमः त्रैवार्तायै नमः दण्डनीत्यै नमः क्रियावृत्यै नमः सद्भृत्यै नमः तारिण्यै नमः श्रद्धायै नमः सद्गत्यै नमः सत्परायणायै नमः सिंहवे नमः भगवत्यै नमः धेनवे नमः कामधेनवे नमः कृपावत्यै नमः वज्रायुधायै नमः वज्रहस्तायै नमः चण्ड्यै नमः चण्डपराक्रमायै नमः गौर्यै नमः सुवर्णवर्णायै नमः रसनायै नमः नासायै नमः चक्षुषे नमः स्पर्शवत्यै नमः रसायै नमः गंधप्रियायै नमः सुगन्धायै नमः कुलदेवतायै नमः अर्चन पूर्ण झाले आता जगदम्भीच्या त्या प्रतिमेला खाळ कुंकू गुलाल अक्षदावहा श्रीखंडं चंदनं दिव्यं गंधाड्यं सुमनोहरं विलेपनम् सुरश्रेष्ठचन्दनम् इक्फुलवः माल्यादीनि सुगन्धीनि मालत्यादिनि वयप्रभो मया हृतानि पूजार्थम् पुष्पाणि प्रतिगृह्यताम् धूपोवळ वनस्पतिरसो धूपो गन्धाड्यौ गन्धोत्तमा आघ्रेयः सर्वदेवानाम् धूपोऽयम् प्रतिगृह्यताम् तु पिवळ सायञ्चवर्ति संयुक्तम् वह्निना योजितम् मयः दीपम् गृहाण देवेश च त्रैलोक्यन्ति विरापः यथाशक्ति समर्पण करा ॐ शर्कराखण्डखाद्यानि दधि क्षीरघृतानि च आहारम् भक्ष च नैवेद्यम् प्रतिगृह्यताम् प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा पूर्णब्रह्मण्ये नमः नैवेद्यं समर्पयामि कापुर्लौ वा कर्पूरगौरम् करुणावतारम् संसारसारम् भुलिगेन्द्रहारम् सदा वसन्तम् हृदयारविन्दे भवम् भवानीसहितं नमामि कर्पूरनीराञ्जनदीपम् समर्पयामि इक्फुल्बहुन्द्या जगदम्बायै नमः मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्कार च नमस्कारान् करोमि मना अपराध सहस्राणि क्रियन्ते अहर्निशं मया दासोय मितिमां मत्वा क्षमस्व परमेश्वरी माता की जय उजव्या हातामध्ये पाणी घ्या म्हणा आनंद यथाशक्ती अष्टोत्तरशत जगदंबा नाम साह्येन अर्चनाख्येन कर्मणा जगदंबार्पणस्तू पाणी ताम्हा सोडून द्या हात जोडा म्हणा विष्णवे नम विष्णवे नम विष्णवे नमहा उद्या आपण एकशे आठ काजू यांनी अर्चन करणार आहोत जय जय रघुवीर समर्थ